आदित्यहृदयम्। ततो युद्धपरिश्रान्तं समरे चिन्त्यया स्थितं रावणं चाग्रधो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य दृष्टुमभ्यागधोरणम् उभागम्या प्रभीध्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावगं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धममुत्तमं रश्मिमन्दं समुद्यन्तं देवासुरनमस्कृतं भूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् भादिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनदःकालो यमः सोमो यफान्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनोः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यसविदा सूर्यः गहः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेतो दिवाकरः हरिदस्वसहस्राक्षिः सप्तः सप्तिर्मरीचिमान् तिमिरोन्मदनः स्वम्भु त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तभनो भास्करो रविः अग्निगर्भो जिते पुत्रः सङ्घः शिशिरनाशनः व्योमनादस्तमो वेदि ऋक्यजुस्सामभारकः घनवृष्टिरभां मित्रो विन्ध्यवीधिप्लवं गमः आदपीमण्डली मृत्युः पिङ्गलः सर्वदापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहधाराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे भास्वदे सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मिदात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकरापाय वह्नये विश्वकर्मणे नमस्तवोऽभिनिघ्नाय रुजये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्चक्रदवश्चैव क्रतूनां बलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् वाजस्पतिदतिराघवः पूजयस्वेन मेकाग्रो देवदेवं जगत्पतिम् एतत्तु गृणुतं जप्त्वा युद्धे च विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वजिष्यसि। एवमुक्त्वा तथागस्यो जगामजयतागतम् एतच्छ्रुत्वा महातेजा नष्टः शोको भवत्तदा धारयामास सुप्रीतो राघवप्रयदात्मवान्। आदित्यं प्रेक्ष्य जप्तारो परं हर्षमवात्मवान् सुजाजन्मसुधिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्येन मगधा वधेत्तस्य धृतो भवत्। अधरविरवधन्दरीक्ष रामं मुदिनमना परमं प्रगृह्यमानः निजिजरपति संशयं विदित्वा सुरगणमध्यगतो वजस्वरेदे। ॐ शान्ति शान्ति। शान्तिः।